नमस्ते इवतु 2ನೇ ಅಧ್ಯಾಯದ 1 ರಿಂದ 40 ಶ್ಲೋಕಗಳು ಅಥವ ದ್ವಿತೀಯೋದ್ಯಾಯಃ ಸಂಖ್ಯಯೋಗಃ ಸಂಜಯವಾಚ ತಂ ತಥಾ ಕೃಪಯಾ ವಿಷ್ಟಮಶ್ರುಪೂರ್ಣಾಕುಲೇಕ್ಷಣಂ ವಿಶೀದಂತಮಿதம் ವಾಕ್ಯಮವಾಚ ಮಧಸೂದನಃ ಶ್ರೀ ಭಗವಾನುವಾಚ कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैव्यं मास्मगमः प्रार्थनैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इशुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो लोके हत्वार्थकामास्तु गुरूनि हैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यदि वा जये नो जयेयुः यानेव हत्वा नजिजीविषामस्तेवस्थिताः प्रमुखेधार्तराष्ट्राः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्याद्यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्यभूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा हृषि केशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः तमुवाच हृषि केशः भारत बभारत सेनयोरुभयोर्मध्ये विशीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्मशोचस्त्वं प्रज्ञावादाश्च भाषसे गतासू न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं ने जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेयशीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षस्वभारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त देहा देहानित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं व्ययेन मजमव्ययं कथं स पुरुषः कङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय न वानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति न वानि देही नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयमक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणोरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं मृतस्य च तस्मादपरिहार्येऽर्थेन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चै शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देही नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वा महारथाः येषां च बहुमतो भूत्वा यास्य लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवा निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्षसे महीम् कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवम् पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्रिमां शृणु बुद्ध्या युक्तो यया प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते ಸ್ವಲ್ಪಮಪ್ಯಸ್ಯ ಮಹತೋ ಮಹತೋಭಯಾತ ಇವತ್ತಿಗೆ ಒಟ್ಟು ನಲವತ್ತು ಶ್ಲೋಕಗಳು ಆದವು ಮುಂದುವರಿದ ಶ್ಲೋಕಗಳೊಂದಿಗೆ ಮತ್ತೆ ಬರ್ತೇನೆ ಧನ್ಯವಾದಗಳು